श्रीसूर्यहृदयस्तोत्रम् व्यास उवाच अथोपतिष्ठेदादित्य मुदीयन्तं समाहितः मन्त्रैस्तु विबुधैर्शौरे ऋग्यजुः सामसंभवैः उपस्थाय महायोगं देवदेवं दिवाकरं कुर्वीत प्रणतिं भौमौ मूर्धा तेनैव मन्त्रतः। ॐ खद्योताय च शान्ताय कारणत्रयहेतवे निवेदयामि चात्मानं नमस्ते ज्ञानरूपिणे नमस्ते घृणिने तुभ्यं सूर्याय ब्रह्मरूपिणे त्वमेव ब्रह्म परममापो ज्योतिरसोऽमृतं भूर्भुवः स्वस्तमोङ्कारः सर्वरुद्रः सनातनः पुरुषः सन्महोऽन्तस्थं प्रणमामि कपर्दिनं त्वमेव विश्वं बहुधा जातयञ्जायते च यत् नमो रुद्राय सूर्याय त्वामहं शरणं गतः प्रत्येतसे नमस्तुभ्यं नमो मेधुष्टमायते नमो नमस्ते रुद्राय त्वामहं शरणं गतः हिरण्यवाहवे तुभ्यं हिरण्यपतये नमः अम्बिकापतये तुभ्यं उमायाः पतये नमः नमोऽस्तु नीलग्रीवाय नमस्तुभ्यं पिनाकिने विलोहिताय भर्गाय सहस्राक्षाय ते नमः नमो हंसाय ते नित्यमादित्याय नमोऽस्तु ते नमस्ते वज्रहस्ताय त्र्यम्बकाय नमो नमः प्रपद्ये त्वां विरूपाक्षं महान्तं परमेश्वरं हिरण्यमये गृहे गुप्ता आत्मानं सर्वदेहिनां नमस्यामि परं ज्योतिर्ब्रह्माणां त्वां परां गतिं विश्वां पशुपतिं भीमं नरनारीशरीरिणं नमः सूर्याय रुद्राय भास्वते परमेष्ठिने उग्राय सर्वभक्षाय त्वां प्रपद्ये सदैव हि एतद्वै सूर्यहृदयं जपत्वास्तवमनुत्तमं प्रातः कालेथ मध्याह्ने नमस्कुर्याद्दिवाकरम् इदं पुत्राय शिष्याय धार्मिकाय द्विजातये प्रदेयं सूर्यहृदयं ब्रह्मणा तु प्रदर्शितं सर्वपापप्रशमनं वेदसारसमुद्भवं ब्राह्मणानां हितं पुण्यमृषिसङ्गैर्निषेवितम् अथाकम्यगृहं विप्र समाचम्येथा विधि प्रज्वाल्य विहिनीं विधिन्वञ्जु भूयाज्जातमेधसं ऋत्विक्पुत्रोऽथ पत्नी वा शिष्यो वापि सहोदरः प्राप्यानुज्ञां विशेषेण जुहुर्युर्वा यथा विधि पवित्रपाणिः पूतात्मा शुक्लाम्बरधरः शुचिः अनन्यमानसो वह्निं जुह्यात् संयतेन्द्रियः। श्रीसूर्याष्टकम् साम्ब उवाच आदिदेव नमस्तुभ्यं प्रसीद मम भास्कर दिवाकर नमस्तुभ्यं प्रभाकर नमोऽस्तु ते सप्तास्वरथमारूढं प्रचण्डं कश्यपात्मजं श्वेतपद्मधरं देवं तं सूर्यं प्रणमाम्यहं लोहितं रथमारूढं सर्वलोकपितामहं महापापहरं देवं तं सूर्यं प्रणमाम्यहं त्रैगुण्यं च महाशूरं ब्रह्मा विष्णु महेश्वरं महापापहरं देवं तं सूर्यं प्रणमाम्यहं बृंहितं तेजः पुञ्जं च वायुमाकाशमेव च प्रभुं च सर्वलोकानां तं सूर्यं प्रणमाम्यहं बन्धूकपुष्पसङ्काशं हारकुण्डलभूषितम् एकचक्रधरं देवं तं सूर्यं प्रणमाम्यहं तं सूर्यं जगत्कर्तारं महातेजः प्रदीपनं महापापहरं देवं तं सूर्यं प्रणमाम्यहं
तं सूर्यं जगतां नाथं ज्ञानविज्ञानमोक्षदं महापापहरं देवं तं सूर्यं प्रणमाम्यहं। सूर्याष्टकं पठेन् नित्यं ग्रहपीडाप्रणाशनम्। अपुत्रो लभते पुत्रं दरिद्रो धनवान् भवेत्। आमिषं मधुपानं च यः करोति रविर्दिने सप्तजन्म भवद्रोगी प्रतिजन्म दरिद्रता। स्त्रीतैलमधुमांसानि यस्त्यजेतु रविर्दिने न व्याधिः शोकदारिद्र्यं सूर्यलोकं स गच्छति। श्री सूर्यनारायणाय नमः। श्री सूर्यकवचं घृणिर्मे शीर्षकं पातु। सूर्यः पातु ललाटकम् आदित्यः पातु नेत्रे द्वे श्रोते पातु दिवाकरः। नासिकां चात्रयी पातु पातु गण्डस्थले रविः। पातुत्तरोष्ठमुष्णांशुर्धरोष्ठमहर्पतिः। दन्तान् पातु जगच्चक्षुः जिह्वां पातु विभावशुः। वक्त्रं पातु सहस्रांशुः चिबुकं पातु शङ्करः। पार्श्वे पातु पतङ्गस्य पृष्ठं पातु प्रभाकरः। कुक्षिं दिनमणिः पातु मध्यं पातु प्रजेश्वरः। पात्वंशुमाली नाभिं मे कटिं पात्वमराग्रणिः। उरु पातु ग्रहपतिः जानुनी पातु सर्वगः। जङ्घे धामनिधिः पातु गुल्फौ पातु प्रभाकरः। मार्ताण्डः पातु पादौ मे पातु मित्रोऽखिलं वपुः। इदमादित्यनामाख्यं कवचं धारयेत् सुधिः। सदीर्घायुः सदा भोगी स्थिरसम्पद्विजायते। धर्मसञ्चारिणो लोके त्रयीश्री सूर्यवर्मणा। आवृतं पुरुषं द्रष्टुं सक्ता वै बिहुबलाः। मित्रयन्तोद्भवन्तस्तं तिष्कर्तुं तदक्षमम्। विरोधिनस्तु सर्वत्र तदाचरणतत्पराः। दारिद्र्यं चैव दौर्भाग्यं मारकस्त्विह दह्यते। सूर्येति सुरराजेति मित्रेति सुमना स्मरन्। पुमान्न प्राप्नुयात् दुःखं शाश्वतं सुखमश्नुते। सर्वोन्नतगुणाधारं सूर्णेयासु प्रकल्पितं। कवचं धारयेद्यस्तु तस्य स्यादखिलं वशं। सदा गदाधरस्यापि छेतुं किं च तदक्षयं। तस्य हस्ते च सर्वापि सिद्धिः प्रत्ययदायिनी। सुखस्वप्ने सदा शूरः स्वस्य वरमोपविष्टवान्। याज्ञवल्क्योस्तवान् सप्तसमक्षं हृदये मुदा। सघृणीः सूर्य आदित्यस्तपनः सविता रविः। कर्मसाक्षी दिनमणिर्मित्रो भानुर्विभुर्हरिः। द्वादशैस्तानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य मृत्युभयं नास्ति स पुत्रो विजयी भवेत्। द्वाभ्यां त्रिभिस्त्रिभिर्वा समन्त्रपद्धितां विज्ञायाष्टाक्षरीमेताम् ओंकारादिजपेत्कृति। मन्त्रात्मकमिदं वर्म मन्त्रवद्गोपयेत्तथा। अमन्दविदुषो पुंसो दातुं तद्दुर्लभं खलु। दुर्लभं भक्तिहीनानां सुलभं पुण्यजीविनां। य इदं पठते भक्त्या शृणुयाद्वा समाहितः तस्य पुण्यफलं वक्तुं शक्यं वर्षकोटिभिः। अथोपतिष्ठेदादित्य मुदीयन्तं समाहितः। मन्त्रेषु विविधैर्शौरे ऋक्यजुः सामसंभवैः। उपस्थाय महायोगं देवदेवं दिवाकरं। कुर्वीत प्रणतिं भौमौ मूर्धा तेनैव मन्त्रतः।
ॐ खद्योताय च शान्ताय कारणत्रयहेतवे निवेदयामि चात्मानां नमस्ते ज्ञानरूपिणे नमस्ते घृणिने तुभ्यं सूर्याय ब्रह्मरूपिणे त्वमेव ब्रह्म परममापो ज्योतिरसोऽमृतं भूर्भुवः स्वस्तमोङ्कारः सर्वरुद्रः सनातनः पुरुषः सन्महोऽन्तस्थं प्रणमामि कपर्दिनं त्वमेव विश्वं बहुधा जातयञ्जायते च यत् नमो रुद्राय सूर्याय त्वामहं शरणं गतः प्रत्येतसे नमस्तुभ्यं नमो मेधुष्टमायते नमो नमस्ते रुद्राय त्वामहं शरणं गतः हिरण्यवाहवे तुभ्यं हिरण्यपतये नमः अम्बिकापतये तुभ्यं उमायाः पतये नमः नमोऽस्तु नीलग्रीवाय नमस्तुभ्यं पिनाकिने विलोहिताय भर्गाय सहस्राक्षाय ते नमः नमो हंसाय ते नित्यमादित्याय नमोऽस्तु ते नमस्ते वज्रहस्ताय त्र्यम्बकाय नमो नमः प्रपद्ये त्वां विरूपाक्षं महान्तं परमेश्वरं हिरण्यमये गृहे गुप्ता आत्मानं सर्वदेहिनां नमस्यामि परं ज्योतिर्ब्रह्माणां त्वां परां गतिं विश्वां पशुपतिं भीमं नरनारीशरीरिणं नमः सूर्याय रुद्राय भास्वते परमेष्ठिने उग्राय सर्वभक्षाय त्वां प्रपद्ये सदैव हि एतद्वै सूर्यहृदयं जपत्वास्तवमनुत्तमं प्रातः कालेथ मध्याह्ने नमस्कुर्याद्दिवाकरम् इदं पुत्राय शिष्याय धार्मिकाय द्विजातये प्रदेयं सूर्यहृदयं ब्रह्मणा तु प्रदर्शितं सर्वपापप्रशमनं वेदसारसमुद्भवं ब्राह्मणानां हितं पुण्यमृषिसङ्गैर्निषेवितम् अथाकम्यगृहं विप्र समाचम्यथा विधि प्रज्वाल्य विहिनीं विधिन्वञ्जु भूयाज्जातवेदसं ऋत्विक्पुत्रोऽथ पत्नी वा शिष्यो वापि सहोदरः प्राप्यानुज्ञां विशेषेण जुहुर्युर्वा यथा विधि पवित्रपाणिः पूतात्मा शुक्लाम्बरधरः शुचिः अनन्यमानसो वह्निं जुह्यात् संयतेन्द्रियः। श्रीसूर्याष्टकम्। साम्ब उवाच आदिदेव नमस्तुभ्यं प्रसीद मम भास्कर दिवाकर नमस्तुभ्यं प्रभाकर नमोऽस्तु ते सप्तास्वरथमारूढं प्रचण्डं कश्यपात्मजं श्वेतपद्मधरं देवं तं सूर्यं प्रणमाम्यहं लोहितं रथमारूढं सर्वलोकपितामहं महापापहरं देवं तं सूर्यं प्रणमाम्यहं त्रैगुण्यं च महाशूरं ब्रह्मा विष्णु महेश्वरं महापापहरं देवं तं सूर्यं प्रणमाम्यहं बृंहितं तेजः पुञ्जं च वायुमाकाशमेव च प्रभुं च सर्वलोकानां तं सूर्यं प्रणमाम्यहं बन्धूकपुष्पसङ्काशं हारकुण्डलभूषितम् एकचक्रधरं देवं तं सूर्यं प्रणमाम्यहं तं सूर्यं जगत्कर्तारं महातेजः प्रदीपनं महापापहरं देवं तं सूर्यं प्रणमाम्यहं तं सूर्यं जगतां नाथं ज्ञानविज्ञानमोक्षदं महापापहरं देवं तं सूर्यं प्रणमाम्यहं सूर्याष्टकं पठेन्नित्यं ग्रहपीडाप्रणाशनम् अपुत्रो लभते पुत्रं दरिद्रो धनवान् भवेत् आमिषं मधुपानं च
यः करोति रविर्दिने सप्तजन्म भवद्रोगी प्रतिजन्म दरिद्रता स्त्रीतैलमधुमांसानि यस्त्यजेतु रविर्दिने न व्याधिः शोकदारिद्र्यं सूर्यलोकं स गच्छति। श्री सूर्यनारायणाय नमः। श्री सूर्यकवचं घृणिर्मे शीर्षकं पातु सूर्यः पातु ललाटकम् आदित्यः पातु नेत्रे द्वे श्रोते पातु दिवाकरः नासिकां च त्रयी पातु पातु गण्डस्थले रविः पातुत्तरोष्ठमुष्णांशुर्धरोष्ठमहर्पतिः दन्तान् पातु जगच्चक्षुः जिह्वां पातु विभावशुः वक्त्रं पातु सहस्रांशुः चिबुकं पातु शङ्करः पार्श्वे पातु पतङ्गस्य पृष्ठं पातु प्रभाकरः कुक्षिं दिनमणिः पातु मध्यं पातु प्रजेश्वरः पात्वंशुमाली नाभिं मे कटिं पात्वमराग्रणिः उरु पातु ग्रहपतिः जानुनी पातु सर्वगः जङ्घे धामनिधिः पातु गुल्फौ पातु प्रभाकरः मार्ताण्डः पातु पादौ मे पातु मित्रोऽखिलं वपुः इदमादित्यनामाख्यं कवचं धारयेत् सुधिः सदीर्घायुः सदा भोगी स्थिरसम्पद्विजायते धर्मसञ्चारिणो लोके त्रयी सूर्यवर्मणा आवृतां पुरुषं द्रष्टुं सक्ता वै बिहुबलाः मित्रयन्तोद्भवन्तस्तं तिष्कर्तुं तदक्षमम् विरोधिनस्तु सर्वत्र तदाचरणतत्पराः दारिद्र्यं चैव दौर्भाग्यं मारकस्त्विह दह्यते सूर्येति सुरराजेति मित्रेति सुमना स्मरन् पुमान्न प्राप्नुयात् दुःखं शाश्वतं सुखमश्नुते सर्वोन्नतगुणाधारं सूर्णेयासु प्रकल्पितं कवचं धारयेद्यस्तु तस्य स्यादखिलं वशं सदा गदाधरस्यापि छेतुं किं च तदक्षयं तस्य हस्ते च सर्वापि सिद्धिः प्रत्ययदायिनी सुखस्वप्ने सदा शूरः स्वस्य वरमोपविष्टवान् याज्ञवल्क्योस्तवान् सप्तसमक्षं हृदये मुदा सघृणिः सूर्य आदित्यस्तपनः सविता रविः कर्मसाक्षी दिनमणिर्मित्रो भानुर्विभुर्हरिः द्वादशैस्तानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य मृत्युभयं नास्ति सपुत्रो विजयी भवेत् द्वाभ्यां त्रिभिस्त्रिभिर्वा समन्त्रपद्धितां विज्ञायाष्टाक्षरीमेताम् ओंकारादिजपेत्कृति मन्त्रात्मकमिदं वर्म मन्त्रवद्गोपयेत्तथा अमन्दविदुषोः पुंसो दातुं तद्दुर्लभं खलु दुर्लभं भक्तिहीनानां सुलभं पुण्यजीविनां य इदं पठते भक्त्या शृणुयाद्वा समाहितः तस्य पुण्यफलं वक्तुं शक्यं वर्षकोटिभिः अथोपतिष्ठेदादित्य मुदीयन्तं समाहितः मन्त्रैस्तु विबुधैर्शौरे ऋक्यजुः सामसंभवैः उपस्थाय महायोगं देवदेवं दिवाकरं कुर्वीत प्रणतिं भौमौ मूर्धा तेनैव मन्त्रतः ॐ खद्यूताय च शान्ताय कारणत्रयहेतवे निवेदयामि चात्मानं नमस्ते ज्ञानरूपिणे नमस्ते घृणिने तुभ्यं सूर्याय ब्रह्मरूपिणे त्वमेव ब्रह्म परममापु ज्योतिरसोऽमृतं भूर्भुवः स्वस्तमोङ्कारः सर्वरुद्रः सनातनः पुरुषः सन्महोऽन्तस्थं प्रणमामि कपर्दिनं
त्वमेव विश्वं बहुधा जातयञ्जायते च यत् नमो रुद्राय सूर्याय त्वामहं शरणं गतः प्रत्येतसे नमस्तुभ्यं नमो मेधुष्टमायते नमो नमस्ते रुद्राय त्वामहं शरणं गतः हिरण्यवाहवे तुभ्यं हिरण्यपतये नमः अम्बिकापतये तुभ्यं उमायाः पतये नमः नमोऽस्तु नीलग्रीवाय नमस्तुभ्यं पिनाकिने विलोहिताय भर्गाय सहस्राक्षाय ते नमः नमो हंसाय ते नित्यमादित्याय नमोऽस्तु ते नमस्ते वज्रहस्ताय त्र्यम्बकाय नमो नमः प्रपद्ये त्वां विरूपाक्षं महान्तं परमेश्वरं हिरण्यमये गृहे गुप्ता आत्मानं सर्वदेहिनां नमस्यामि परं ज्योतिर्ब्रह्माणं त्वां परां गतिं विश्वां पशुपतिं भीमं नरनारी शरीरिणं नमः सूर्याय रुद्राय भास्वते परमेष्ठिने उग्राय सर्वभक्षाय त्वां प्रपद्ये सदैव हि एतद्वै सूर्यहृदयं जपत्वास्तवमनुत्तमं प्रातः कालेथ मध्याह्ने नमस्कुर्याद्दिवाकरम् इदं पुत्राय शिष्याय धार्मिकाय द्विजातये प्रदेयं सूर्यहृदयं ब्रह्मणा तु प्रदर्शितं सर्वपापप्रशमनं वेदसारसमुद्भवं ब्राह्मणानां हितं पुण्यं मृषिसङ्गैर्निषेवितम् अथाकम्यगृहं विप्र समाचम्यथा विधि प्रज्वाल्य विहिनीं विधिन्वञ्जु भूयाज्जातमेधसं ऋत्विक्पुत्रोऽथ पत्नी वा शिष्यो वापि सहोदरः प्राप्यानुज्ञां विशेषेण जुहुर्युर्वा यथा विधि पवित्रपाणिः पूतात्मा शुक्लाम्बरधरः शुचिः अनन्यमानसो वह्निं जुह्यात् संयतेन्द्रियः। श्रीसूर्याष्टकम्। साम्ब उवाच आदिदेव नमस्तुभ्यं प्रसीद मम भास्कर दिवाकर नमस्तुभ्यं प्रभाकर नमोऽस्तु ते सप्तास्वरथमारूढं प्रचण्डं कश्यपात्मजं श्वेतपद्मधरं देवं तं सूर्यं प्रणमाम्यहं लोहितं रथमारूढं सर्वलोकपितामहं महापापहरं देवं तं सूर्यं प्रणमाम्यहं त्रैगुण्यं च महाशूरं ब्रह्मा विष्णु महेश्वरं महापापहरं देवं तं सूर्यं प्रणमाम्यहं बृंहितं तेजः पुञ्जं च वायुमाकाशमेव च प्रभुं च सर्वलोकानां तं सूर्यं प्रणमाम्यहं बन्धूकपुष्पसङ्काशं हारकुण्डलभूषितम् एकचक्रधरं देवं तं सूर्यं प्रणमाम्यहं तं सूर्यं जगत्कर्तारं महातेजः प्रदीपनं महापापहरं देवं तं सूर्यं प्रणमाम्यहं तं सूर्यं जगतां नाथं ज्ञानविज्ञानमोक्षदं महापापहरं देवं तं सूर्यं प्रणमाम्यहं सूर्याष्टकं पठेन्नित्यं ग्रहपीडाप्रणाशनम् अपुत्रो लभते पुत्रं दरिद्रो धनवान् भवेत् आमिषं मधुपानं च यः करोति रविर्दिने सप्तजन्म भवद्रोगी प्रतिजन्म दरिद्रता स्त्रीतैलमधुमांसानि यस्त्यजेतु रविर्दिने न व्याधिः शोकदारिद्र्यं सूर्यलोकं स गच्छति। श्रीसूर्यनारायणाय नमः। श्रीसूर्यकवचं घृणिर्मे शीर्षकं पातु सूर्यः पातु ललाटकं
आदित्यः पातु नेत्रे द्वे श्रोते पातु दिवाकरः नासिकां चात्रयी पातु पातु गण्डस्थले रविः पातुत्तरोष्ठमुष्णांशुर्धरोष्ठमहर्पतिः दन्तान् पातु जगच्चक्षुः जिह्वां पातु विभावशुः वक्त्रं पातु सहस्रांशुः चिबुकं पातु शङ्करः पार्श्वे पातु पतङ्गस्य पृष्ठं पातु प्रभाकरः कुक्षिं दिनमणिः पातु मध्यं पातु प्रजेश्वरः पात्वंशुमाली नाभिं मे कटिं पात्वमराग्रणिः उरु पातु ग्रहपतिः जानुनी पातु सर्वगः जङ्घ्रिधाम्निधिः पातु गुल्फौ पातु प्रभाकरः मार्ताण्डः पातु पादौ मे पातु मित्रोऽखिलं वपुः इदमादित्यनामाख्यं कवचं धारयेत् सुधिः सदीर्घायुः सदा भोगी स्थिरसम्पद्विजायते धर्मसञ्चारिणो लोके त्रयीश्रीसूर्यवर्मणा आवृतां पुरुषं द्रष्टुं सक्ता वै बिहुबलाः मित्रयन्तोद्भवन्तस्तं तिष्कर्तुं तदक्षमम् विरोधिनस्तु सर्वत्र तदाचरणतत्पराः दारिद्र्यं चैव दौर्भाग्यं मारकस्त्विह दह्यते सूर्येति सुरराजेति मित्रेति सुमना स्मरन् पुमान्न प्राप्नुयात् दुःखं शाश्वतं सुखमश्नुते सर्वोन्नतगुणाधारं सूर्णेयासु प्रकल्पितं कवचं धारयेद्यस्तु तस्य स्यादखिलं वशं सदा गदाधरस्यापि छेतुं किं च तदक्षयं तस्य हस्ते च सर्वापि सिद्धिः प्रत्ययदायिनी सुखस्वप्ने सदा शूरः स्वस्य वरमोपविष्टवान् याज्ञवल्क्योस्तवान् सप्तसमक्षं हृदये मुदा सघृणीः सूर्य आदित्यस्तपनः सविता रविः कर्मसाक्षी दिनमणिर्मित्रो भानुर्विभुर्हरिः द्वादशैस्तानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य मृत्युभयं नास्ति स पुत्रो विजयी भवेत् द्वाभ्यां त्रिभिस्त्रिभिर्वा समन्त्रपद्धितां विज्ञायाष्टाक्षरीमेताम् ओंकारादिजपेत्कृति मन्त्रात्मकमिदं वर्म मन्त्रवद्गोपयेत्तथा अमन्दविदुषोः पुंसो दातुं तद्दुर्लभं खलु दुर्लभं भक्तिहीनानां सुलभं पुण्यजीविनां य इदं पठते भक्त्या शृणुयाद्वा समाहितः तस्य पुण्यफलं वक्तुं शक्यं वर्षकोटिभिः अथोपतिष्ठेदादित्य मुदीयन्तं समाहितः मन्त्रैस्तु विबुधैर्शौरे ऋग्यजुः सामसंभवैः उपस्थाय महायोगं देवदेवं दिवाकरं कुर्वीत प्रणतिं भौमौ मूर्धा तेनैव मन्त्रतः ॐ खद्यूताय च शान्ताय कारणत्रयहेतवे निवेदयामि चात्मानं नमस्ते ज्ञानरूपिणे नमस्ते घृणिने तुभ्यं सूर्याय ब्रह्मरूपिणे त्वमेव ब्रह्म परममापु ज्योतिरसोऽमृतं भूर्भुवः स्वस्तमोङ्कारः सर्वरुद्रः सनातनः पुरुषः सन्महोऽन्तस्थं प्रणमामि कपर्दिनं त्वमेव विश्वं बहुधा जातयञ्जायते च यत् नमो रुद्राय सूर्याय त्वामहं शरणं गतः प्रत्येतसे नमस्तुभ्यं नमो मेधुष्टमायते नमो नमस्ते रुद्राय त्वामहं शरणं गतः हिरण्यवाहवे तुभ्यं हिरण्यपतये नमः अम्बिकापतये तुभ्यं उमायाः पतये नमः
नमोऽस्तु नीलग्रीवाय नमस्तुभ्यां पिनाकिने विलोहिताय भर्गाय सहस्राक्षाय ते नमः। नमो हंसाय ते नित्यमादित्याय नमोऽस्तु ते। नमस्ते वज्रहस्ताय त्र्यम्बकाय नमो नमः। प्रपद्ये त्वां विरूपाक्षां महान्तां परमेश्वरं हिरण्यमये गृहे गुप्ता आत्मानं सर्वदेहिनां नमस्यामि परं ज्योतिर्ब्रह्माणां त्वां परां गतिं विश्वां पशुपतिं भीमं नरनारी शरीरिणं नमः सूर्याय रुद्राय भास्वते परमेष्ठिने उग्राय सर्वभक्षाय त्वां प्रपद्ये सदैव हि एतद्वै सूर्यहृदयं जपत्वास्तवमनुत्तमं प्रातः कालेऽथ मध्याह्ने नमस्कुर्याद्दिवाकरम् इदं पुत्राय शिष्याय धार्मिकाय द्विजातये प्रदेयं सूर्यहृदयं ब्रह्मणा तु प्रदर्शितं सर्वपापप्रशमनं वेदसारसमुद्भवं ब्राह्मणानां हितं पुण्यमृषिसङ्गैर्निषेवितम् अथाकम्यगृहं विप्र समाचम्येथा विधि प्रज्वाल्य विहिनीं विधिन्वञ्जु भूयाज्जातवेदसं ऋत्विक्पुत्रोऽथ पत्नी वा शिष्यो वापि सहोदरः प्राप्यानुज्ञां विशेषेण जुहुर्युर्वा यथा विधि पवित्रपाणिः पूतात्मा शुक्लाम्बरधरः शुचिः अनन्यमानसो वह्निं जुह्यात् संयतेन्द्रियः। श्रीसूर्याष्टकम्। साम्ब उवाच आदिदेव नमस्तुभ्यं प्रसीद मम भास्कर दिवाकर नमस्तुभ्यं प्रभाकर नमोऽस्तु ते। सप्तास्वरथमारूढं प्रचण्डं कश्यपात्मजं श्वेतपद्मधरं देवं तं सूर्यं प्रणमाम्यहं। लोहितं रथमारूढं सर्वलोकपितामहं महापापहरं देवं तं सूर्यं प्रणमाम्यहं। त्रैगुण्यं च महाशूरं ब्रह्मा विष्णु महेश्वरं महापापहरं देवं तं सूर्यं प्रणमाम्यहं। बृंहितं तेजः पुञ्जं च वायुमाकाशमेव च प्रभुं च सर्वलोकानां तं सूर्यं प्रणमाम्यहं। बन्धूकपुष्पसङ्काशं हारकुण्डलभूषितम् एकचक्रधरं देवं तं सूर्यं प्रणमाम्यहं। तं सूर्यं जगत्कर्तारं महातेजः प्रदीपनं महापापहरं देवं तं सूर्यं प्रणमाम्यहं। तं सूर्यं जगतां नाथं ज्ञानविज्ञानमोक्षदं महापापहरं देवं तं सूर्यं प्रणमाम्यहं। सूर्याष्टकं पठेन्नित्यं ग्रहपीडाप्रणाशनम् अपुत्रो लभते पुत्रं दरिद्रो धनवान् भवेत्। आमिषं मधुपानं च यः करोति रविर्दिने सप्तजन्म भवद्रोगी प्रतिजन्म दरिद्रता। स्त्रीतैलमधुमांसानि यस्त्यजेतु रविर्दिने न व्याधिः शोकदारिद्र्यं सूर्यलोकं स गच्छति। श्रीसूर्यनारायणाय नमः। श्रीसूर्यकवचं घृणिर्मे शीर्षकं पातु सूर्यः पातु ललाटकम् आदित्यः पातु नेत्रे द्वे श्रोते पातु दिवाकरः नासिकां चात्रयी पातु पातु गण्डस्थले रविः पातुत्तरोष्ठमुष्णांशुर्धरोष्ठमहर्पतिः दन्तान् पातु जगच्चक्षुः जिह्वां पातु विभावशुः वक्त्रं पातु सहस्रांशुः चिबुकं पातु शङ्करः
पार्श्वे पातु पतंगस्य पृष्ठां पातु प्रभाकरः कुक्षिं दिनमणिः पातु मध्यां पातु प्रजेश्वरः पात्वंशुमाली नाभिं मे कटिं पात्वमराग्रणिः उरु पातु ग्रहपतिः जानुनी पातु सर्वगः जंघ्रिधाम निधिः पातु गुल्फौ पातु प्रभाकरः मार्ताण्डः पातु पादौ मे पातु मित्रोऽखिलं वपुः इदमादित्यनामाख्यं कवचं धारयेत् सुधिः सदीर्घायुः सदा भोगी स्थिरसम्पद्विजायते धर्मसञ्चारिणो लोके त्रयीश्री सूर्यवर्मणा आवृतां पुरुषां द्रष्टुं सक्ता वै बिहुबलाः मित्रयन्तोद्भवन्तस्तां तिष्कर्तुं तदक्षमं विरोधिनस्तु सर्वत्र तदाचरणतत्पराः दारिद्र्यं चैव दौर्भाग्यं मारकस्त्विह दह्यते सूर्येति सुरराजेति मित्रेति सुमना स्मरन् पुमान्न प्राप्नुयात् दुःखं शाश्वतं सुखमश्नुते सर्वोन्नतगुणाधारं सूर्णेयासु प्रकल्पितं कवचं धारयेद्यस्तु तस्य स्यादखिलं वशं सदा गदाधरस्यापि छेतुं किं च तदक्षयं तस्य हस्ते च सर्वापि सिद्धिः प्रत्ययदायिनी सुखस्वप्ने सदा शूरः स्वस्य वरमोपविष्टवान् याज्ञवल्क्योस्तवान् सप्तसमक्षं हृदये मुदा सघृणिः सूर्य आदित्यस्तपनः सवितारविः कर्मसाक्षी दिनमणिर्मित्रो भानुर्विभुर्हरिः द्वादशैस्तानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य मृत्युभयं नास्ति सपुत्रो विजयी भवेत् द्वाभ्यां त्रिभिस्त्रिभिर्वा समन्त्रपद्धितां विज्ञायाष्टाक्षरीमेतां ओंकारादिजपेत्कृति मन्त्रात्मकमिदं वर्म मन्त्रवद्गोपयेत्तथा अमन्दविदुषो पुंसो दातुं तद्दुर्लभं खलु दुर्लभं भक्तिहीनानां सुलभं पुण्यजीविनां य इदं पठते भक्त्या शृणुयाद्वा समाहितः तस्य पुण्यफलं वक्तुं शक्यं वर्षकोटिभिः अथोपतिष्ठेदादित्य मुदीयन्तं समाहितः मन्त्रेषु विबुधैर्शौरे ऋक्यजुः सामसंभवैः उपस्थाय महायोगं देवदेवं दिवाकरं कुर्वीत प्रणतिं भौमौ मूर्धा तेनैव मन्त्रतः ॐ खद्योताय च शान्ताय कारणत्रयहेतवे निवेदयामि चात्मानं नमस्ते ज्ञानरूपिणे नमस्ते घृणिने तुभ्यं सूर्याय ब्रह्मरूपिणे त्वमेव ब्रह्म परममापु ज्योतिरसोऽमृतं भूर्भुवः स्वस्तमोङ्कारः सर्वरुद्रः सनातनः पुरुषः सन्महोऽन्तस्थं प्रणमामि कपर्दिनं त्वमेव विश्वं बहुधा जातयञ्जायते च यत् नमो रुद्राय सूर्याय त्वामहं शरणं गतः प्रत्येतसे नमस्तुभ्यं नमो मेधुष्टमायते नमो नमस्ते रुद्राय त्वामहं शरणं गतः हिरण्यवाहवे तुभ्यं हिरण्यपतये नमः अम्बिकापतये तुभ्यं उमायाः पतये नमः नमोऽस्तु नीलग्रीवाय नमस्तुभ्यं पिनाकिने विलोहिताय भर्गाय सहस्राक्षाय ते नमः नमो हंसाय ते नित्यमादित्याय नमोऽस्तु ते नमस्ते वज्रहस्ताय त्र्यंबकाय नमो नमः प्रपद्ये त्वां विरूपाक्षं महान्तं परमेश्वरं हिरण्यमये गृहे गुप्ता
पात्मानं सर्वदेहिनां नमस्यामि परं ज्योतिर्ब्रह्माणं त्वां परां गतिं विश्वां पशुपतिं भीमं नरनारी शरीरिणं नमः सूर्याय रुद्राय भास्वते परमेष्ठिने उग्राय सर्वभक्षाय त्वां प्रपद्ये सदैव हि एतद्वै सूर्यहृदयं जपत्वास्तवमनुत्तमं प्रातः कालेथ मध्याह्ने नमस्कुर्याद्दिवाकरम् इदं पुत्राय शिष्याय धार्मिकाय द्विजातये प्रदेयं सूर्यहृदयं ब्रह्मणा तु प्रदर्शितं सर्वपापप्रशमनं वेदसारसमुद्भवं ब्राह्मणानां हितं पुण्यमृषिसङ्गैर्निषेवितम् अथाकम्यगृहं विप्र समाचम्येथा विधि प्रज्वाल्य विहिनीं विधिन्वञ्जु हुयाज्जातवेदसं ऋत्विक्पुत्रोऽथ पत्नी वा शिष्यो वापि सहोदरः प्राप्यानुज्ञां विशेषेण जुहुर्युर्वा यथा विधि पवित्रपाणिः पूतात्मा शुक्लाम्बरधरः शुचिः अनन्यमानसो वह्निं जुह्यात् संयतेन्द्रियः। श्रीसूर्याष्टकम्। साम्ब उवाच आदिदेव नमस्तुभ्यं प्रसीद मम भास्कर दिवाकर नमस्तुभ्यं प्रभाकर नमोऽस्तु ते सप्तास्वरथमारूढं प्रचण्डं कश्यपात्मजं श्वेतपद्मधरं देवं तं सूर्यं प्रणमाम्यहं लोहितं रथमारूढं सर्वलोकपितामहं महापापहरं देवं तं सूर्यं प्रणमाम्यहं त्रैगुण्यं च महाशूरं ब्रह्मा विष्णु महेश्वरं महापापहरं देवं तं सूर्यं प्रणमाम्यहं बृंहितं तेजः पुञ्जं च वायुमाकाशमेव च प्रभुं च सर्वलोकानां तं सूर्यं प्रणमाम्यहं बन्धूकपुष्पसङ्काशं हारकुण्डलभूषितम् एकचक्रधरं देवं तं सूर्यं प्रणमाम्यहं तं सूर्यं जगत्कर्तारं महातेजः प्रदीपनं महापापहरं देवं तं सूर्यं प्रणमाम्यहं तं सूर्यं जगतां नाथं ज्ञानविज्ञानमोक्षदं महापापहरं देवं तं सूर्यं प्रणमाम्यहं सूर्याष्टकं पठेन्नित्यं ग्रहपीडाप्रणाशनम् अपुत्रो लभते पुत्रं दरिद्रो धनवान् भवेत् आमिषं मधुपानं च यः करोति रविर्दिने सप्तजन्म भवद्रोगी प्रतिजन्म दरिद्रता स्त्रीतैलमधुमांसानि यस्त्यजेतु रविर्दिने न व्याधिः शोकदारिद्र्यं सूर्यलोकं स गच्छति। श्रीसूर्यनारायणाय नमः। श्रीसूर्यकवचं घृणिर्मे शीर्षकं पातु सूर्यः पातु ललाटकम् आदित्यः पातु नेत्रे द्वे श्रोते पातु दिवाकरः नासिकां चात्रयी पातु पातु गण्डस्थले रविः पातुत्तरोष्ठमुष्णांशुर्धरोष्ठमहर्पतिः दन्तान् पातु जगच्चक्षुः जिह्वां पातु विभावशुः वक्त्रं पातु सहस्रांशुः चिबुकं पातु शङ्करः पार्श्वे पातु पतङ्गस्य पृष्ठं पातु प्रभाकरः कुक्षिं दिनमणिः पातु मध्यं पातु प्रजेश्वरः पात्वंशुमाली नाभिं मे कटिं पात्वमराग्रणिः पुरु पातु ग्रहपतिः जानुनी पातु सर्वगः जङ्घ्रिधाम निधिः पातु गुल्फौ पातु प्रभाकरः
मार्ताण्डः पातु पादौ मे पातु मित्रोऽखिलं वपुः इदमादित्यनामाख्यं कवचं धारयेत् सुधिः स दीर्घायुः सदा भोगी स्थिरसम्पद्विजायते धर्मसञ्चारिणो लोके त्रयीश्रीसूर्यवर्मणा आवृतां पुरुषं द्रष्टुं सक्ता वै बिहुबलाः मित्रयन्तोद्भवन्तस्तं तिष्कर्तुं तदक्षमं विरोधिनस्तु सर्वत्र तदाचरणतत्पराः दारिद्र्यं चैव दौर्भाग्यं मारकस्त्विह दह्यते सूर्येति सुरराजेति मित्रेति सुमना स्मरन् पुमान्न प्राप्नुयात् दुःखं शाश्वतं सुखमश्नुते सर्वोन्नतगुणाधारं सूर्णेयासु प्रकल्पितं कवचं धारयेद्यस्तु तस्य स्यादखिलं वशं सदा गदाधरस्यापि छेतुं किं च तदक्षयं तस्य हस्ते च सर्वापि सिद्धिः प्रत्ययदायिनी सुखस्वप्ने सदा शूरः स्वस्य वरमोपविष्टवान् याज्ञवल्क्योस्तवान् सप्तसमक्षं हृदये मुदा सघृणीः सूर्य आदित्यस्तपनः सवितारविः कर्मसाक्षी दिनमणिर्मित्रो भानुर्विभुर्हरिः द्वादशैस्तानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य मृत्युभयं नास्ति स पुत्रो विजयी भवेत् द्वाभ्यां त्रिभिस्त्रिभिर्वा समन्त्रपद्धितां विज्ञायाष्टाक्षरीमेताम् ओंकारादिजपेत्कृति मन्त्रात्मकमिदं वर्म मन्त्रवद्गोपयेत्तथा अमन्दविदुषो पुंसो दातुं तद्दुर्लभं खलु दुर्लभं भक्तिहीनानां सुलभं पुण्यजीविनां य इदं पठते भक्त्या शृणुयाद्वा समाहितः तस्य पुण्यफलं वक्तुं शक्यं वर्षकोटिभिः अथोपतिष्ठेदादित्य मुदीयन्तं समाहितः मन्त्रेषु विबुधैर्शौरे ऋग्यजुः सामसंभवैः उपस्थाय महायोगं देवदेवं दिवाकरं कुर्वीत प्रणतिं भौमौ मूर्धा तेनैव मन्त्रतः ॐ खद्योताय च शान्ताय कारणत्रयहेतवे निवेदयामि चात्मानं नमस्ते ज्ञानरूपिणे नमस्ते घृणिने तुभ्यं सूर्याय ब्रह्मरूपिणे त्वमेव ब्रह्म परममापु ज्योतिरसोऽमृतं भूर्भुवः स्वस्तमोङ्कारः सर्वरुद्रः सनातनः पुरुषः सन्महोऽन्तस्थं प्रणमामि कपर्दिनं त्वमेव विश्वं बहुधा जातयञ्जायते च यत् नमो रुद्राय सूर्याय त्वामहं शरणं गतः प्रत्येतसे नमस्तुभ्यं नमो मेधुष्टमाय ते नमो नमस्ते रुद्राय त्वामहं शरणं गतः हिरण्यवाहवे तुभ्यं हिरण्यपतये नमः अम्बिकापतये तुभ्यं उमायाः पतये नमः नमोऽस्तु नीलग्रीवाय नमस्तुभ्यं पिनाकिने विलोहिताय भर्गाय सहस्राक्षाय ते नमः नमो हंसाय ते नित्यमादित्याय नमोऽस्तु ते नमस्ते वज्रहस्ताय त्र्यम्बकाय नमो नमः प्रपद्ये त्वां विरूपाक्षं महान्तं परमेश्वरं हिरण्यमये गृहे गुप्ता आत्मानं सर्वदेहिनां नमस्यामि परं ज्योतिर्ब्रह्माणं त्वां परां गतिं विश्वां पशुपतिं भीमं नरनारीशरीरिणं नमः सूर्याय रुद्राय भास्वते परमेष्ठिने उग्राय सर्वभक्षाय त्वां प्रपद्ये सदैव हि एतद्वै सूर्यहृदयं जपत्वा स्तवमनुत्तमं
प्रातः कालेथ मध्याह्ने नमस्कुर्याद्दिवाकरम् इदं पुत्राय शिष्याय धार्मिकाय द्विजातये प्रदेयं सूर्यहृदयं ब्रह्मणा तु प्रदर्शितं सर्वपापप्रशमनं वेदसारसमुद्भवं ब्राह्मणानां हितं पुण्यमृषिसङ्गैर्निषेवितम् अथाकम्यगृहं विप्र समाचम्येथा विधि प्रज्वाल्य विहिनीं विधिन्वञ्जु हुयाज्जातवेदसम् ऋत्विक्पुत्रोऽथ पत्नी वा शिष्यो वापि सहोदरः प्राप्यानुज्ञां विशेषेण जुहुर्युर्वा यथा विधि पवित्रपाणिः पूतात्मा शुक्लाम्बरधरः शुचिः अनन्यमानसो वह्निं जुह्यात् संयतेन्द्रियः। श्रीसूर्याष्टकम्। साम्ब उवाच आदिदेव नमस्तुभ्यं प्रसीद मम भास्कर दिवाकर नमस्तुभ्यं प्रभाकर नमोऽस्तु ते सप्तास्वरथमारूढं प्रचण्डं कश्यपात्मजं श्वेतपद्मधरं देवं तं सूर्यं प्रणमाम्यहं लोहितं रथमारूढं सर्वलोकपितामहं महापापहरं देवं तं सूर्यं प्रणमाम्यहं त्रैगुण्यं च महाशूरं ब्रह्मा विष्णु महेश्वरं महापापहरं देवं तं सूर्यं प्रणमाम्यहं बृंहितं तेजः पुञ्जं च वायुमाकाशमेव च प्रभुं च सर्वलोकानां तं सूर्यं प्रणमाम्यहं बन्धूकपुष्पसङ्काशं हारकुण्डलभूषितम् एकचक्रधरं देवं तं सूर्यं प्रणमाम्यहं तं सूर्यं जगत्कर्तारं महातेजः प्रदीपनं महापापहरं देवं तं सूर्यं प्रणमाम्यहं तं सूर्यं जगतां नाथं ज्ञानविज्ञानमोक्षदं महापापहरं देवं तं सूर्यं प्रणमाम्यहं सूर्याष्टकं पठेन्नित्यं ग्रहपीडाप्रणाशनम् अपुत्रो लभते पुत्रं दरिद्रो धनवान् भवेत् आमिषं मधुपानं च यः करोति रविर्दिने सप्तजन्म भवद्रोगी प्रतिजन्म दरिद्रता स्त्रीतैलमधुमांसानि यस्त्यजेतु रविर्दिने न व्याधिः शोकदारिद्र्यं सूर्यलोकं स गच्छति। श्रीसूर्यनारायणाय नमः। श्रीसूर्यकवचं घृणिर्मे शीर्षकं पातु सूर्यः पातु ललाटकम् आदित्यः पातु नेत्रे द्वे श्रोते पातु दिवाकरः नासिकां चात्रयी पातु पातु गण्डस्थले रविः पातुत्तरोष्ठमुष्णांशुर्धरोष्ठमहर्पतिः दन्तान् पातु जगच्चक्षुः जिह्वां पातु विभावशुः वक्त्रं पातु सहस्रांशुः चिबुकं पातु शङ्करः पार्श्वे पातु पतङ्गस्य पृष्ठं पातु प्रभाकरः कुक्षिं दिनमणिः पातु मध्यं पातु प्रजेश्वरः पात्वंशुमाली नाभिं मे कटिं पात्वमराग्रणिः उरु पातु ग्रहपतिः जानुनी पातु सर्वगः जङ्घ्रिधाम निधिः पातु गुल्फौ पातु प्रभाकरः मार्ताण्डः पातु पादौ मे पातु मित्रोऽखिलं वपुः इदमादित्यनामाख्यं कवचं धारयेत् सुधिः सदीर्घायुः सदा भोगी स्थिरसम्पद्विजायते धर्मसञ्चारिणो लोके त्रयीश्री सूर्यवर्मणा आवृतां पुरुषं द्रष्टुं सक्ता वै विह्वलाः मित्रयन्तोद्भवन्तस्तं
तिष्कर्तुं तदक्षमम् विरोधिनस्तु सर्वत्र तदाचरणतत्पराः दारिद्र्यं चैव दौर्भाग्यं मारकस्त्विह दह्यते सूर्येति सुरराजेति मित्रेति सुमना स्मरन् पुमान्न प्राप्नुयात् दुःखं शाश्वतं सुखमश्नुते सर्वोन्नतगुणाधारं सूर्णेयासु प्रकल्पितं कवचं धारयेद्यस्तु तस्य स्यादखिलं वशं सदा गदाधरस्यापि छेतुं किं च तदक्षयं तस्य हस्ते च सर्वापि सिद्धिः प्रत्ययदायिनी सुखस्वप्ने सदा शूरः स्वस्य वरमोपविष्टवान् याज्ञवल्क्योस्तवान् सप्तसमक्षं हृदये मुदा सघृणिः सूर्य आदित्यस्तपनः सवितारविः कर्मसाक्षी दिनमणिर्मित्रो भानुर्विभुर्हरिः द्वादशैस्तानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य मृत्युभयं नास्ति स पुत्रो विजयी भवेत् द्वाभ्यां त्रिभिस्त्रिभिर्वा समन्त्रपद्धितं विज्ञायाष्टाक्षरीमेताम् ओंकारादिजपेत्कृति मन्त्रात्मकमिदं वर्म मन्त्रवद्गोपयेत्तथा अमन्दविदुषो पुंसो दातुं तद्दुर्लभं खलु दुर्लभं भक्तिहीनानां सुलभं पुण्यजीविनां य इदं पठते भक्त्या शृणुयाद्वा समाहितः तस्य पुण्यफलं वक्तुं शक्यं वर्षकोटिभिः।